हरिः ओम् श्री गुरुभ्यो नमः। भगवद्गीता द्वितीयोऽध्यायः श्लोकम् 9। संजय उवाच संजय उवाच एवमुक्त्वा हृषीकेशम् हृषीकेशम् गुडाकेशः परन्तप गुडाकेशः परन्तप न योत्स्य इति गोविन्दम् न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः उक्त्वा तूष्णीं बभूवः संजय उवाच संजय उवाच एवमुक्त्वा हृषीकेशम् गुडाकेशः परन्तप एवमुक्त्वा हृषीकेशम् गुडाकेशः परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः संजय उवाच एवमुक्त्वा हृषीकेशम् गुडाकेशः परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः